नमस्कार भावेश आगच्छतु सर्वकुशलं वा सर्वकुशलम्। उपविशतु जलं स्वीकरोतु धन्यवादः। चायं कॉफी वा किमपि मास्तु, इदानीं भोजनम् आवश्यकम्। भोजनं सिद्धम् एवम् अस्ति आसनं ग्रहणं करोतु कृपया परिवेशयतु। भोजने किं किम् अस्ति? भोजने व्यञ्जनम् अस्ति मोदकः अस्ति रोटिकाम् अस्ति अवलेः अस्ति दालम् अपि अस्ति तर्हि शीघ्रं ददातु। स्वीकरोतु लवणम् अपि स्वीकरोतु आं ददातु। किञ्चित् तक्रम् अपि आवश्यकम्। स्वीकरोतु लवणम् अपि स्वीकरोतु धन्यवादः। एकां रोटिकां ददातु। स्वीकरोतु अवलेः अपि अस्ति आवश्यकं वा मास्तु, इदानीं भोजनं ददातु। स्वीकरोतु दालम् अपि स्वीकरोतु धन्यवादः। अन्य किमपि आवश्यकं वा इदानीं मास्तु, मम भोजनं समाप्तम्। भोजनं रुचिकरम् अस्ति। धन्यवादः